गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। या कुन्देन्दु तुषारमण्डिता च्युत शंकर प्रभृति सरस्वती भगवती निःशेषजा बुद्धि प्रकाशिका बुद्धि प्रकाशिका। अस्तु, अयम् आरम्भः शुभाय भवतु। अद्य अस्माकं राधामाधव आदर्श संस्कृत महाविद्यालयस्य यूट्यूब द्वारा ऑनलाइन योगसूत्र व्याख्यानमालायाः तृतीय दिवसः भवति। इतः पूर्वं सूत्रद्वयस्य व्याख्यानं जातम्। अद्य तृतीय सूत्रस्य व्याख्यानं भविष्यति। तत्र व्याख्याता भवति अस्मदीयः प्रियः अस्माकं महाविद्यालयस्य नवनियुक्तः आचार्यः रघुमहोदयः। अहमिदानीं सम्प्रार्थे आचार्यः रघुमहोदयः स्वकीयं व्याख्यानं प्रारम्भयति। जयतु संस्कृतं, जयतु भारतम्। अस्तु। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रीगुरुभ्यो नमः। उपस्थितेभ्यः सर्वेभ्यः विद्वज्जनेभ्यः मम प्रणामाः। उपस्थितेभ्यः आचार्येभ्यः ज्येष्ठेभ्यश्च मम प्रणामाः। अस्माकं व्याख्यानं प्रवर्तमानं वर्तते। तत्र इदं तृतीयं दिनं। प्रथमदिने अथ योगानुशासनम् इति सूत्रस्य अर्थः अवलोकितः। अथ शब्दस्य अर्थः अवगतः। इतः परं योगशास्त्रम् आरब्धम् इति वेदितव्यम् इति सूत्रार्थः तत्र निश्चितः। ततः परं योगः चित्तवृत्तिनिरोधः इति योगस्य स्वरूपम् उक्तम्। तत्र युज समाधौ इति धातुना निष्पन्नः योगशब्दः। तदनुसारेण चित्तवृत्तिनिरोधः योगः इति अर्थः उक्तः। इतः परं तृतीयेन सूत्रेण तदा द्रष्टुः स्वरूपे अवस्थानम् इति द्रष्टुः विषये निरूपणं क्रियते। एतत् सूत्रस्य अवगमात् प्राक् कश्चन योगशास्त्रस्य सिद्धान्तः अवगन्तव्यः भवति। तद्मया प्राक् निरूप्यते। योगसिद्धान्त अनुसारेण चैतन्यमात्रस्वरूपः भवति पुरुषः। इतः परं मया पुरुषः इति पदप्रयोगः क्रियते जीवः इत्यस्मिन् अर्थे। जीवः भवति केवल चैतन्यस्वरूपः। केवल चैतन्यस्वरूपश्चेदपि जीवे
मन आदिषु विद्यमानाः धर्माः आरोप्यन्ते। तत् कथम् इति पश्चाद् विस्तरशः निरूप्यते अविद्यायाः स्वरूपनिरूपणवेलायां। प्रथमं सामान्यतया तु अर्थं वदामि। यथा कश्चित् अयोगोलः वह्नौ स्थाप्यते, यदा वह्नौ स्थाप्यते तदानीम् अयोगोलके वह्नेः आरोपः क्रियते। ततः अनन्तरं ततः अयोगोलस्य निवारणं कृतं। ततः पृच्छ्यते कः दहति इति। तदानीम् अयोगोलः दहति इति कश्चित् वदति। तत्र कः वस्तुतः दहति? वह्निरेव दहति, परन्तु अयोगोलः दहति इति प्रयोगः क्रियते। तत्र कारणम् अयोगोलः अन्यः वह्निः अन्यः इति पृथक् पृथक् ग्रहणं नास्ति, किन्तु अध्यासः जातः वर्तते। द्वयोः वह्नि अयोगोलकयोः अध्यासः जातः अस्ति इत्यतः अयोगोलकः दहति इति वदति, वह्निः दहति इति वक्तव्ये। इदमेव अध्यासपदेन उच्यते। इदमेव अस्मिन् योगशास्त्रे अविद्या इति पदेन कथ्यते। अविद्यायाः स्वरूपं पश्चात् निरूप्यते, परन्तु तस्य सामान्यतया अर्थः मया इदानीम् उक्तः। इतः परं केचन आरोपाः पुरुषे अपि जायन्ते, ते आरोपाः निरूप्यन्ते। पुरुषः केवल चैतन्यस्वरूपः, तस्मिन् चैतन्यस्वरूपे पुरुषे चित्ते विद्यमानाः धर्माः आरोप्यन्ते। चित्ते के धर्माः सन्ति इति एतावता प्राग् अधीतमस्ति। चित्ते सुखादयः धर्माः भवन्ति। कदाचित् सत्वगुणः अधिकः अस्ति चेत् सुखं भवति, रजोगुणः अधिकः चेत् प्रवृत्त्यादिकं भवति, तमोगुणः अधिकः चेत् तदानीम् आलस्यादिकं भवति। तथा च चित्ते अनेके धर्माः सन्ति। इतः परं चित्तस्य पुरुषस्य च आरोपः जायते इति अवगन्तव्यम्। चित्तम् अन्यत्, पुरुषः जीवः अन्यः इति नावगम्यते। जीवचित्तयोः परस्परम् आरोपः जायते। इदमेव अविद्या इति पदेन कथ्यते। शास्त्रान्तरे अध्यासः इति पदेन च कथ्यते। एवम् अध्यासः जातः। पुरुषः अन्यः, पुरुषः अन्यः, चित्तम् अन्यत् इति नावगम्यते। ततः परं ये तावत् चित्तस्य धर्माः सन्ति, ते चित्तस्य धर्माः अत्र आयान्ति। विनिमयः जायते। चित्तस्य के धर्माः? चित्तस्य सुखादयः धर्माः। चित्तस्य सुखादयः धर्माः पुरुषे आरोप्यन्ते। अतः पुरुषः अहं सुखी, अहं दुःखी इत्यादि रूपेण भावनां करोति। एतावत् पर्यन्तं मया चैतन्यस्वरूपः पुरुषः इति निरूपितं, चित्तस्य धर्माः पुरुषे आरोप्यन्ते इति च निरूपितम्। इतः परं सूत्रस्य व्याख्यानार्थं प्रयासः क्रियते। तदा द्रष्टुः स्वरूपे अवस्थानम् इति अस्ति। तदा नाम यदा चित्तवृत्तेः निरोधः भवति तदा इति अर्थः। यदा चित्तवृत्तेः निरोधः भवति तदा द्रष्टुः पुरुषस्य स्वरूपे अवस्थानं भवति। स्वस्वरूपे अवस्थानं भवति। केवलं चैतन्यमात्र स्वरूपः पुरुषः भवति इति अर्थः। अत्र उदाहरणं व्याख्याकारैः किञ्चित् प्रदर्शितमस्ति, तदुदाहरणं वदामि। किञ्चित् स्फटिकं वर्तते, तत् स्फटिकं पुष्पस्य उपरि संस्थाप्यते। यदा पुष्पस्य उपरि स्फटिकं संस्थाप्यते तदा पुष्पस्य यद् रूपं तदेव रूपं प्रतिभाति स्फटिके अपि। एवमेव यदा ततः पुष्पम् अपसार्यते, स्फटिकम् अन्यत्र नीयते, तदानीं स्फटिकस्य यो स्वभावः, यः स्वभावः, सः स्वभावः एव तिष्ठति। एवमेव प्रकृते अपि यदा पुरुषस्य
चित्तवृत्तिनिरोधाः भवन्ति तदा स्वस्वरूपे अवस्थानं भवति। इदमेव अभिप्रेत्य आह भगवान् सूत्रकारः तदा द्रष्टुः स्वरूपे अवस्थानम् इति। तृतीय सूत्रस्य अर्थः जातः। इतः परं चतुर्थ सूत्रस्य अर्थः निरूप्यते। चतुर्थ सूत्रं वर्तते वृत्तिसारूप्यम् इतरत्र इति। यदा चित्तवृत्तिनिरोधः नास्ति, चित्तवृत्तिनिरोधं विहाय अन्यस्याम् अवस्थायां तिष्ठति पुरुषः तदा का स्थितिः इति अस्मिन् सूत्रे निरूप्यते। एतत् सूत्रस्य निरूपणात् प्राक् प्राक्तनसूत्रे दृष्टम् उदाहरणमेव पुनः पर्यालोचयामः। प्राक्तनसूत्रे अस्माभिः दृष्टं स्फटिकं पुष्पस्य उपरि स्थाप्यते, तदा पुष्पस्य यो वर्णः, पुष्पस्य यद् रूपं तदेव रूपं स्फटिके दृश्यते इति। इत्थमेव यदा पुरुषः वृत्त्यादिकम् आत्मनि अनुभवति अथवा चित्तम् आत्मनि आरोपयति तदानीं चित्ते ये ये धर्माः सन्ति तान् धर्मान् आत्मनि अनुभवति। उदाहरणार्थम् अत्र यत्किञ्चित् मम इष्टं वस्तु उपलब्धम्, यदा इष्टं वस्तु उपलभ्यते तदा सुखं जायते। सुखम् इति चित्तस्य कश्चित् धर्मः चित्ते जायते। चित्तम् अन्यत् पुरुषः अन्यः, परन्तु चित्त पुरुषयोः मध्ये विवेको नास्ति, अतः परस्पर अध्यासः वर्तते। तथा च परस्पर अध्यासवशात् चित्तस्य यो धर्मः सुखमिति तत् गच्छति पुरुषे। पुरुषः तदा चिन्तयति अहं सुखी इति। वस्तुतः सुखं कुत्र वर्तते? चित्ते वर्तते। तत्र चित्ते विद्यमानं सुखम् आरोप्यते पुरुषे। एवं वृत्तिसारूप्यम् इतरत्र। इतरत्र इति शब्दस्य निरोधाद् व्युत्थाने सति इति अर्थः। निरोधः नास्ति, तद् भिन्न अवस्थायां वृत्तिसारूप्यं भवति। वृत्तिः यथा भवति तत्स्वरूपः भवति पुरुषः। वृत्तिः यदि सुखरूपा अस्ति तर्हि पुरुषः सुखी भवति, यदि वृत्तिः दुःखरूपा अस्ति तर्हि पुरुषः दुःखी भवति। एवं वृत्तिसारूप्यम् इतरत्र इति सूत्रस्य व्याख्यानम्। वृत्तयः निरोद्धव्याः इति उक्तम्। वृत्तैनां निरोधः एव योगः इति च उक्तम्। इतः परं प्रश्नः आयाति कति वृत्तयः सन्ति इति। तत्र निर्देशार्थम् आचार्याः वृत्तयः कति सन्ति इति कथयन्ति। वृत्तयः पञ्चतयः क्लिष्टाः। पञ्चतयः इत्यत्र तयप् प्रत्ययः वर्तते। तयप् प्रत्ययः अवयवार्थे वर्तते। तथा च पञ्च अवयवाः यासां ताः पञ्चतयः इति अर्थः सिद्ध्यति। तथा च वृत्तयः पञ्चतयः क्लिष्टाः अक्लिष्टाः। क्लिष्टाः अक्लिष्टाः वृत्तयः काः इति अग्रिमसूत्रे निरूप्यते। तत् अग्रिमकक्षायाम् अवलोकयामः। धन्यवादाः।